संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हम कई लकारों के बारे में जानकारी प्राप्त कर रहे थे। उनमें परस्मैपदी धातुओं के लकार रूप कैसे बनते हैं यह हमने देखा। इस पाठ में आगे चलकर आत्मनेपदी धातुओं के लकार रूप का अभ्यास करेंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठेषु वयं लिङ्लकार विषये ज्ञातवन्तः। इदानीम् अन्यम् एकं नूतनम् अंशं जानीमः। आरम्भे कानिचन वाक्यानि वदामि। बालकः पठति, वृक्षः कम्पते, शिशुः रोदिति, माता वन्दते, बालकः आगच्छति, भिक्षुकः याचति, भिक्षुकः याचते। इदानीम् अहं कानिचन वाक्यानि उक्तवान्। एतेषां वाक्यानां क्रियापदानि अहं लिखित्वा भवतां पुरतः स्थापयामि। एवं अत्र अहं 6 रूपाणि लिखितवान्। पठति, आगच्छति, याचति, कम्पते, वन्दते, याचते। एतेषु कः भेदः अस्ति किञ्चित् पश्यामः। पठति, कम्पते, एवं पठति इत्यत्र ति इति अन्ते अस्ति, कम्पते इत्यत्र ते अन्ते अस्ति, आगच्छति ति अन्ते अस्ति, वन्दते ते अन्ते अस्ति। अत्र तु याचति याचते एकस्य एव क्रियापदस्य ति इत्यपि अन्ते अस्ति, ते इत्यपि अन्ते अस्ति। पठति इत्यत्र पठति, परन्तु अग्रे धातुः अन्यः। पठति इत्यस्य ते अन्त्ये यदस्ति तादृशं रूपं न लिखितम्। एवमेव आगच्छति इत्यस्यापि तथैव ति इति केवलम् अन्ते अस्ति, ते इति अन्ते यदस्ति तादृशं रूपं न लिखितं। परन्तु याचति याचते एवं एकत्र ति अन्ते अस्ति, एकत्र ते अन्ते अस्ति। एवं वयं पश्यामः। तर्हि कः विशेषः अस्ति? एते अत्र परस्मैपदिनः, एते आत्मनेपदिनः। पठति, आगच्छति, याचति, कम्पते, वन्दते, याचते। एवं परस्मैपदिनां पङ्क्तिः, आत्मनेपदिनां पङ्क्तिः। अत्र एकः विशेषः, याचति याचते। एतत् क्रियापदं तु स्थानद्वये अपि अस्ति, परन्तु पठति इति तु परस्मैपदी एव। पठति इति क्रियापदं पठते इति न भवति, पठति इत्येव परस्मैपदी रूपम्। आगच्छति इत्यपि तथैव, आगच्छते इति रूपं न भवति, परस्मैपदी रूपमेव। कम्पते इति अस्ति आत्मनेपदी रूपम्, एतस्य कम्पति इति रूपं कदापि न भवति, यतः आत्मनेपदी धातुरेव एषः। वन्दते इत्यपि तथैव, एतस्य वन्दति इति रूपं कदापि न भवति। परन्तु याच धातोः रूपद्वयमपि अस्ति, कारणम् एषः धातुः उभयपदी धातुः, अतः याचति याचते। एवं क्रियापदेषु परस्मैपदिनः, आत्मनेपदिनः, उभयपदिनः इति व्यवस्था अस्ति। एवं धातवः त्रिविधाः सन्ति। परस्मैपदी धातवः, आत्मनेपदी धातवः, उभयपदी धातवः इति। परस्मैपदीनाम् उदाहरणं पठति, गच्छति, आगच्छति, उपविशति, लिखति, खादति इत्यादि। आत्मनेपदीनाम् उदाहरणानि तु कम्पते, वन्दते, शोभते, लङ्घते, ढयते इत्यादीनि। उभयपदिनः विरलाः। याचति याचते, पचति पचते, करोति कुरुते, गृह्णाति गृह्णीते इत्यादीनि रूपाणि सन्ति। पठति, लिखति,
आदि परस्मैपदी धातु का लट लकार रूप है। वर्तते, कंपते आदि आत्मनेपदी धातु का लट लकार रूप है। याचति, याचते आदि तो उभयपदी का रूप है। इदानीन्तनावधौ वयम् आत्मनेपदी धातूनां विषये, तेषां रूपाणां विषये, तेषां वाक्यप्रयोगविषये सम्यक् अभ्यासं कुर्मः। वयं ज्ञातवन्तः बालकः वन्दते, वृक्षः कम्पते, शिशुः लङ्घते इत्यादीनि रूपाणि वयं दृष्टवन्तः। एतादृशानि वाक्यानि भवन्तः कानिचन वदन्ति वा? भवान् वदतु। चोरः पलायते, भाषणकारः भाषते, सूर्यः प्रकाशते, सः वन्दते। समीचीनम्। इदानीम् अहं वन्दधातोः लट् लकारस्य सर्वाणि रूपाणि लिखामि। वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे। इदानीम् एतत् पाठयामि, मिलित्वा वदन्तु। वन्दते, वन्देते, वन्दन्ते, वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दध्वे, वन्दसे, वन्देते, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे। वन्दे, वन्दावहे, वन्दामहे। उत्तमम्। परस्मैपदी धातु के लट लकार रूपों से आत्मनेपदी धातुओं के रूप भिन्न प्रकार के होते हैं। वंद धातु का सारे नव रूप अभी दिखाया गया। इदानीं वयम् एतेषाम् उपयोगं कृत्वा वाक्यानि वदामः। प्रथमतः लट् लकारस्य प्रथमपुरुष एकवचनस्य उपयोगं कृत्वा कानिचन वाक्यानि वदामि। पुरुषः मन्दिरं गत्वा वन्दते, कपिः वृक्षात् वृक्षं लङ्घते, चोरः अन्धकारे पलायते, अध्यक्षः भाषते, सेवकः यजमानं सेवते, छात्रः देवं प्रार्थयते, उद्याने सस्यं वर्धते, आकाशे खगः डयते। एवम् अत्यन्तं सरलानि सन्ति। एतादृशानि वाक्यानि भवन्तः वदन्ति वा? भवान् वदतु। महाराजः आसन्दे विराजते, उत्तमम्। सूर्यः आकाशे प्रकाशते, उत्तमम्। बालिका सभायां लज्जते, उत्तमम्। भयेन तस्य हस्तः कम्पते, निर्धनः धनं कामयति, सः कष्टं सहते, बालकः उद्याने रमते, युद्धे भीरुः पलायते, महिला चित्रं वीक्षते, छात्रा स्पर्धते, बालकः मधुरं खादित्वा मोदते, उद्यानवने महावृक्षः वर्तते। बहु समीचीनं। भवन्तः वन्दधातोः यथा ज्ञातवन्तः तथैव बहूनां धातूनां लट् लकार रूपाणि ज्ञातवन्तः, वाक्ये प्रयोगमपि कृतवन्तः। इदानीं वयं द्विवचने किञ्चित् अभ्यासं कुर्मः। बालकः वन्दते एकवचनं, बालकौ वन्देते, शिशु लङ्घेते, छात्रौ प्रार्थयेते, मूर्खौ पलायेते, देवं शिष्यौ वन्देते। एतादृशानि रूपाणि द्विवचने भवन्ति। एतादृशानि वाक्यानि भवन्तः वदन्ति वा? इदानीम् अहं प्रथमपुरुषस्य एकवचने वाक्यानि वदामि। भवन्तः परिवर्त्य द्विवचनवाक्यानि वदन्तु। यथा खगः
डयते खगौ डयेते एवं परिवर्त्य वदन्तु। बालकः वन्दते भाषणकारः भाषते पुस्तकं विद्यते बालकः एधते कर्मकरः सेवते चोरः पलायते भिक्षुकः प्रार्थयते बालिका मोदते सस्यं वर्धते वृक्षः शोभते सः खिद्यते महाराजः राजते विषयः भासते बहु समीचीनं। भवन्तः द्विवचनरूपाणि अपि सम्यक् एव वदन्ति। तर्हि बहुवचनरूपाणि अपि वयं पश्यामः, कानिचन उक्त्वा अभ्यासमपि कुर्मः। बालकाः वन्दन्ते, शिष्याः गुरुं सेवन्ते, मूर्खाः कक्ष्यातः पलायन्ते, याचकाः यजमानं प्रार्थयन्ते। एवं रूपाणि सरलानि सन्ति। कानिचन वदन्ति वा? भवान् वदतु। ते विषयम् ऊहन्ते ते कार्यार्थं प्रयतन्ते। उत्तमम्। विद्यालये पुस्तकानि विद्यन्ते ते दूरदर्शनम् अवलोकन्ते मित्राणि कष्टं सहन्ते ते किं मन्यन्ते उत्तमम्। उद्याने पुष्पाणि विराजन्ते ताः भगिन्यः सर्वदा लज्जन्ते भिक्षुकाः मार्गे याचन्ते महिलाः वातायनात् वीक्षन्ते उत्तमम्। सस्यानि वेगेन वर्धन्ते बालकाः क्रीडाङ्गणे वर्तन्ते उत्तमम्। इदानीं मध्यमपुरुषस्य रूपाणि उपयुज्य वाक्यानि वदामः। प्रथमतः त्वं देवं वन्दसे, भवान् वन्दते, त्वं वन्दसे, त्वं गुरुं वन्दसे वा? बालिके, त्वं किमर्थं लज्जसे? त्वं तत्र शोभसे। त्वं किमर्थं प्रार्थयसे? त्वं तस्मिन् आसन्दे विराजसे। एतादृशानि वाक्यानि इदानीं भवन्तः वदन्तु। त्वं किमर्थं कम्पसे? त्वं किमर्थं तत्र वर्तसे? त्वं किमर्थम् एवं भाषसे त्वं कुत्र अवलोकसे? समीचीनम्। एवं बहु सम्यक् वाक्यानि उक्तवन्तः। एवमेव मध्यमपुरुषस्य द्विवचनं कथं भवति? द्वित्राणि वाक्यानि वदामि। युवां देवं किं प्रार्थयेथे? युवां किमर्थं तत्र वर्तेथे? एवं द्विवचने रूपाणि। मध्यमपुरुष बहुवचन रूपाणि तु एवं भवन्ति। यूयं देवं वन्दध्वे, यूयं तत्र विराजध्वे, यूयम् अत्र वर्तध्वे। एवं भवन्ति वाक्यानि। उत्तमपुरुषे वयं जानीमः एकं प्रसिद्धं वाक्यं, वन्दे मातरं, मातरं वन्दे। एवमत्र वन्दधातोः उत्तमपुरुष एकवचने रूपम् अस्ति। अहं मातरं वन्दे इत्यर्थः। भारतमातरं वन्दे, वन्दे भारतमातरम्, एतत्तु प्रसिद्धमस्ति। एवम् अहं देवं वन्दे, अहं गुरुं वन्दे, अहं भारतमातरं वन्दे इत्यादीनि रूपाणि भवन्ति। एवमेव आवां वन्दावहे,
आवां गुरुं वन्दावहे, आवां अत्र वर्तावहे इत्यादीनि वाक्यानि। बहुवचने वयं प्रातःकाले देवं वन्दामहे, वयं अत्र वर्तामहे। इदानीम् अहम् उत्तमपुरुषस्य एकवचनरूपं स्वीकृत्य वाक्यं वदामि। भवन्तः परिवर्त्य बहुवचने वदन्तु। यथा अहं वन्दे, वयं वन्दामहे। अहम् अत्र वर्ते, अहं न याचे, अहं देवं प्रार्थये, अहं कदापि न पलाये, अहं मोदकं खादित्वा मोदे, अहं किंचिदपि न स्पन्दे, अहं विषयं मन्ये, अहम् एवम् ऊहे, अहं कष्टं सहे। बहु उत्तमम्। एवं वयम् एतेषां सम्यक् अभ्यासं कृतवन्तः। एक वचन से बहुवचन में परिवर्तन का अभ्यास अभी तक आपने देखा। इदानीम् एतेन प्रकारेण वदन्तु। प्रथमपुरुष एकवचने एकः एकं वाक्यं वदति, अन्यः द्विवचने, अन्यः बहुवचने। एवं क्रमेण वयं वाक्यानि वदामः। भवान् वदतु। भीरुः पलायते, भीरुः पलायेते, भीरवः पलायन्ते। भवान् वदतु। भक्तः कामयते, भक्तौ कामयेते। भवान् वदतु। त्वं किम् अवलोकसे? यूयं किम् अवलोकद्वे। भवान् वदतु। अहं भारतमातरं वन्दे। आवां भारतमातरं वन्दामहे। भवन्तः आत्मनेपदिनः लट्लकारस्य सर्वाणि रूपाणि ज्ञातवन्तः, सम्यक् प्रयोगमपि कृतवन्तः। भवन्तः बहु निपुणाः सन्ति भोः। विभिन्न लकारों में आत्मनेपदी धातुओं के रूप अलग अलग प्रकार के होते हैं। यह हम अगले पाठ में देखेंगे। गुरौ न प्राप्यते यत्तत् नान्यत्रापि हि लभ्यते। गुरौ न प्राप्यते यत् तत् नान्यत्रापि हि लभ्यते। गुरुप्रसादात् सर्वं तु, गुरुप्रसादात् सर्वं तु प्राप्नोत्येव न संशयः। प्राप्नोत्येव न संशयः। प्राप्नोत्येव न संशयः। गुरौ न प्राप्यते यत्तत् नान्यत्रापि हि लभ्यते। गुरुप्रसादात् सर्वं तु प्राप्नोत्येव न संशयः। प्राप्नोत्येव न संशयः। एतस्मिन् सुभाषिते गुरोः महिमा वर्णितः अस्ति। गुरुः सर्वसमर्थः। गुरोः सकाशात् वयं सर्वमपि प्राप्तुं शक्नुमः। गुरोः सकाशात् यत् न प्राप्यते तदन्यत्र न लभ्यते एव।
एवं गुरोः यदि वयं सेवां कुर्मः तर्हि वयं सर्वविधमपि प्राप्तुं शक्नुमः। गुरोः सेवा अतः अवश्यं करणीया। तदा गुरोः प्रसादः यः लभ्यते तस्मात् प्रसादात् अस्माभिः सर्वं प्राप्तुं शक्यते। इस सुभाषित में गुरु के महिमा का वर्णन किया गया है। गुरु के पास सब कुछ प्राप्त होता है। गुरु के पास जो नहीं मिलता वह दूसरे कहीं और भी नहीं मिल सकता। गुरु के प्रसाद से संशय के बिना हमें सब कुछ मिल सकता है। कबीरदासः काशीनगरे वसति स्म। तस्य गृहे सायङ्कालसमये भजनं प्रचलति स्म। गृहस्थाः आगच्छन्ति स्म, भजनं कुर्वन्ति स्म। कदाचित् भजनान्ते स्वकीयं सन्देहमपि पृष्ट्वा उत्तरं प्राप्य गच्छन्ति स्म। कदाचित् एकः गृहस्थः आगतवान्। भजनस्य अन्ते कबीरदासं पृष्टवान्, स्वामिन्, मम गृहे प्रतिदिनं कलहः प्रचलति। मम पत्नी अतीव कलहप्रिया अस्ति। तत्कारणतः गृहस्य पुत्राणाम् उपरि कुसंस्कारः जायमानः अस्ति। गृहस्य शान्तिः एव नष्टा अस्ति। भवान् कृपया एतस्याः समस्यायाः उत्तरं वदतु भोः इति। कबीरदासः तन्तुवयनकार्ये मग्नः आसीत्। किञ्चिदिव कार्यं स्थगयित्वा चिन्तयति। क्षणानन्तरं पुनः स्वकार्ये मग्नः भवति। किञ्चित् कालानन्तरं पत्नीं वदति, भोः, तन्तुवयनार्थं प्रकाशः न पर्याप्तः, एकं दीपम् आनीय स्थापयतु इति। कबीरस्य पत्नी अन्तः मौनेन गच्छति, दीपम् आनयति, स्थापयति। गृहस्थस्य आश्चर्यं। तन्तुवयनकार्यार्थं यथेष्टं प्रकाशः अस्ति, तथापि कबीरदासः वदति दीपम् आनयतु इति। पत्नी अपि सम्भाषणं विना अन्तः गच्छति, दीपम् आनीय स्थापयति। अतिथेः भक्तस्य गृहस्थस्य आश्चर्यं भवति। किञ्चित् कालानन्तरं कबीरदासस्य पत्नी लोयि चषकद्वयेन पानकम् आनयति। एकं पत्ये ददाति, एकम् अतिथये ददाति। अतिथिः पातुम् आरम्भं करोति। अनुभवति पानकं लवणमयमस्ति, शर्करायाः स्थाने लवणं स्थापितमस्ति। लोयि आगत्य पुनः पृच्छति, पानकं रुचिकरमस्ति वा, पानके शर्करा पर्याप्ता वा, इतोपि शर्करा आवश्यकी वा इति पृच्छति। तदा कबीरदासः वदति, पानकं रुचिकरमस्ति, शर्करा पर्याप्ता अस्ति, पुनः किमर्थं शर्करा इति पृच्छति। पत्नी मौनेन एव तिष्ठति। इदानीं पुनः गृहस्थस्य आश्चर्यं। लवणं स्थापयित्वा पानकं मधुरम् अस्ति वा इति पृच्छति। कबीरमहोदयः सन्तोषेण लवणमयं पानकं पिबति। अहो आश्चर्यम् इति गृहस्थः आश्चर्यम् अनुभवति। गृहस्थः स्वसमस्यां स्मृत्वा पुनः पृच्छति, स्वामिन्, मम समस्यायाः उत्तरं वदतु इति। तदा कबीरदासः हसन् इव वदति, भोः, इदानीं दृष्टवान् किल, भवता किञ्चित् सहनीयं, भवतः पत्न्या किञ्चित् सहनीयं, तदा एव कुटुम्बस्य जीवनं मधुरं भवति। अस्माकं संस्कारः पुत्रेषु जायते। यदि वयम् उत्तमतया व्यवहरामः, पुत्राणाम् उपरि उत्तमः संस्कारः भवति, पुत्राः अस्मान् अनुसरन्ति इति। इदानीं गृहस्थस्य ज्ञानोदयः अभवत्। गृहस्य समस्यायां मम पात्रम् अपि अस्ति इति। सः कबीरं प्रणमति, निर्गच्छति। अनन्तरं कदापि पत्न्यै न क्रुध्यति, कलहं न करोति, कष्टं सहते, उत्तमं जीवनं करोति, पुत्राः उत्तमं संस्कारं प्राप्नुवन्ति। धन्यवादः। नमो नमः। इसी के साथ यह पाठ अभी समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।